यद्धात्रा निजभालपट्टलिखितं यद्धात्रा निजभालपट्टलिखितं स्तोकं महद्वाधनं तत्प्राप्नोति मरुस्थलेऽपि नितराम् तत्प्राप्नोति मरुस्थलेऽपि नितराम् मेरौ च नातोऽधिकम् तद्धीरो भव वित्तवत्सु कृपणाम् तद्धीरो भव वित्तवत्सु कृपणाम् वृत्तिं वृथा मा कृथाः कूपे पश्य पयोनिधावपि घटो गृह्णाति तुल्यं जलम् पदविभागः यत् धात्रा निजभालपट्टलिखितं स्तोकं महत् वा धनं तत् प्राप्नोति मरुस्थले अपि नितरां मेरौ च न अतः अधिकं तत् धीरः भव वित्तवत्सु कृपणां वृत्तिं वृथा मा अकृथाः विभागं कुर्मः चेत् मा अकृथाः माङ्योगे इति मा अस्ति चेत् अकारस्य लोपः भवति वस्तुतः तु मा अकृथाः कूपे पश्य पयोनिधौ अपि घटः गृह्णाति तुल्यं जलम् भर्तृहरिः कञ्चन जनं दृष्टवान् सः जनः किं करोति इति चेत् ये वित्तवन्तः जनाः सन्ति वित्तवन्तः धनिकाः जनाः सन्ति तेषां सर्वेषां पुरतः गत्वा कृपणां वृत्तिं करोति नाम याचनं करोति अत्यन्तं कृपणं व्यवहारं करोति धनिकानां समीपं गत्वा कदा दद्यात् किञ्चित् दद्यात् वा इति पुनः पुनः अपेक्षां करोति कृपणां वृत्तिं करोति तादृशं जनम् उद्दिश्य भर्तृहरिः वदति भवान् वृथा प्रयत्नं न करोतु किमर्थमिति चेत् केन किं प्राप्तव्यमिति ब्रह्मा अत्र लिखितवान् भवति कुत्र लिखितवान् भवति ललाटपट्टे ललाटम् एतदस्ति कीदृशं ललाटम् इति चेत् पट्टं नाम शिला ललाटपट्टे लिखितं भवति केन इति चेत् धात्रा धाता नाम ब्रह्मा धात्रा नाम ब्रह्मणा धात्रा ब्रह्मणा ललाटपट्टे यत् लिखितम् अस्ति भवतः ललाटे भवान् एतावन्ति रूप्यकाणि प्राप्नोतु इति ब्रह्मा लिखितवान् अस्ति चेत् तद् स्तोकं वा भवतु महत् वा भवतु स्तोकं नाम अल्पं किञ्चित् स्तोकं नाम महत् नाम अधिकं भवान् एतावत् अल्पं धनं प्राप्नोतु अथवा एतावत् अधिकं धनं प्राप्नोतु इति ब्रह्मणा यत् लिखितम् अस्ति तद् निश्चयेन भवान् प्राप्नोति भवान् कुत्र भवतु यत्र कुत्रापि भवतु तदर्थं वदति सः मरुस्थलेऽपि भवान् आवश्यकं चेत् मरुस्थलं गत्वा यत्र कुत्रापि तिष्ठतु भारतदेशे चेत् राजस्थाने मरुभूमौ तिष्ठतु अथवा दुबै इत्यादि विदेशं गत्वा यत्र कुत्रापि मरुभूमौ तिष्ठतु मरुस्थलेऽपि वा भवतु अथवा मेरौ मेरुपर्वते वा तिष्ठतु मेरुः उकारान्तशब्दः मेरौ सप्तमी विभक्ति एकवचनं मेरौ वा तिष्ठतु नितरां प्राप्नोति 100% अवश्यं प्राप्नोति न ततः अधिकं
यावद् लिखितमस्ति तावदेव प्राप्नोति, एकं रूप्यकमपि अधिकं न प्राप्नोति। ब्रह्मणा भवतः ललाटपट्टे यद् लिखितमस्ति तावदेव धनं भवान् प्राप्नोति। भवान् मरुभूमौ वा तिष्ठतु, मेरुपर्वतस्य उपरि वा तिष्ठतु, मङ्गळूरुनगरे वा तिष्ठतु, दिल्लीनगरे वा तिष्ठतु, प्राप्नोति एव, न ततोऽधिकं, ततोपि अधिकं तु सर्वथा न प्राप्नोति। अतः वदति धात्रा निजभालपट्टलिखितं, निज नाम स्वकीयम् इत्यर्थः। संस्कृतभाषायाः निजः, कन्नडभाषायाः निज न, तत्र निज नाम स्वकीयम् इत्यर्थः। स्वकीयललाटपट्टे ब्रह्मणा यत् लिखितमस्ति तद् स्तोकं वा भवतु महद्वा भवतु, स्तोकं महद्वा अल्पं वा भवतु अधिकं वा धनं भवतु, तद् मरुस्थलेपि वा भवतु मेरौ वा भवतु नितराम् आप्नोति, निश्चयेन प्राप्नोति, न ततोऽधिकं, ततोपि अधिकं भवान् न प्राप्नोति। अतः सा अग्रे वदति तत् धीरो भव, तस्मात् कारणात् भवान् धीरः भवतु। इदानीम् अत्यन्तं याचनां कुर्वन् अस्ति किल, धीरः भवतु, तस्मात् त्वं धीरः भव। वित्तवत्सु कृपणां वृत्तिं वृथा मा कृता। वित्तवन्तः धनिकाः ये सन्ति, धनिकेषु वित्तवत्सु, धनिकेषु कृपणां वृत्तिं, दीनं व्यवहारं, दैन्यपूर्णव्यवहारं, कृपणां वृत्तिं मा अकृथाः, भवान् मा करोतु, त्वं मा कुरु। तेषां समीपं गत्वा दैन्यपूर्णं व्यवहारं मा करोतु। याचनं स्यात्, अन्यत् किमपि तेषां सेवां करोति, सा ददाति इति मत्वा एतत् न करोतु। अतः वित्तवत्सु कृपणां वृत्तिं मा अकृथाः, न करोतु एव। तत्र एकाम् उपमां दर्शयति। भवतः ललाटे यद् लिखितमस्ति तदेव प्राप्नोति। भवान् एक कोट्यधीशस्य समीपे कार्यं करोतु अथवा एक सामान्यस्य समीपे वा कार्यं करोतु, भवतः ललाटे यद् लिखितमस्ति तदेव प्राप्नोति। कथम् इति चेत् पश्य, घटः अस्ति, एषः घटः, जलग्रहणार्थं वयं घटस्य उपयोगं कुर्मः। घटं यदि कूपे प्रेषयति, घटः पूर्णः भवति चेत् घटस्य सामर्थ्यं यावदस्ति 10 लीटर् वा 12 लीटर् वा तत् समानं तावत् जलं गृह्णाति कूपे। पयोनिधिं गच्छति चेदपि, पयोनिधिः समुद्रं, समुद्रं गच्छति चेदपि घटं यदि तत्र स्थापयति तावदेव जलं गृह्णाति। कूपे चेत् स्वल्पं जलं गृह्णाति, समुद्रे चेत् अधिकं जलं गृह्णाति इत्यस्ति वा? नास्ति। तत्र अस्ति जलं, कूपे किञ्चित् अस्ति, समुद्रे तावत् जलमस्ति, किन्तु घटस्य सामर्थ्यं कियदस्ति? एवमेव भवतः ललाटे यद् लिखितमस्ति तदेव प्राप्नोति। कथम् अभवत् वा? अतः पश्य, घटः कूपे पयोनिधौ, पयोनिधिः समुद्रः, कूपे समुद्रे च तुल्यं जलं गृह्णाति, समानं जलं गृह्णाति। पुनः एकवारम् अन्वयं वदामि। धात्रा निजभालपट्टलिखितं यत् अस्ति तद् स्तोकं महत्वा धनं भवतु, स्तोकं महत्वा स्वल्पम् अधिकं वा धनं भवतु, तत् मरुस्थले अपि मेरौ अपि नितराम् आप्नोति, भवान् प्राप्नोति, अथवा मनुष्यः प्राप्नोति इत्यर्थः। न ततोऽधिकं, ततोऽधिकं न प्राप्नोति। अग्रिमं वाक्यमस्ति तत् नाम तस्मात् कारणात् धीरः भव। यम् उद्दिश्य सः वदन्नस्ति, सः वदति त्वं धीरः भव, तद्धीरो भव। वित्तवत्सु धनिकेषु कृपणां वृत्तिं, दैन्यपूर्णं व्यवहारं मा कृथाः, मा कुरु।
तादृश दैन्यपूर्णव्यवहारं भवान् मा करोतु। किमर्थम् इति चेत् पश्य, घटः कूपे पयोनिधौ अपि समुद्रेपि तुल्यं जलं गृह्णाति, समानपरिमितं समानपरिमाणं जलं गृह्णाति, न अधिकं न वा न्यूनम्। सर्वे शब्दाः ज्ञाताः वा? यद्धात्रा अस्ति, यत् धात्रा यद्धात्रा जष्ट्वसन्धिः अस्ति। विस्तरेण अनन्तरम् आवश्यकं चेत् वदामि। तकारस्य दकारः आगतः, यद्धात्रा। अनन्तरं महद्वा इत्यत्रापि महत् वा महद्वा कः सन्धिः? जष्ट्वसन्धिः। मरुस्थले अपि मरुस्थलेपि पूर्वरूपसन्धिः अस्ति, पूर्वरूपसन्धिः अस्ति। नातोऽधिकं, न अतः अधिकं, न अतः नाथः कः सन्धिः? सवर्णदीर्घसन्धिः। अतः अधिकं अतोऽधिकं, प्रथमं विसर्गसन्धिः, उकारः गुणः, अनन्तरं पूर्वरूपसन्धिः। नातोऽधिकं। तत् धीरः, पुनः तद्धीरः जष्ट्वसन्धिः। तत् धीरः तद्धीरो, दकारागतः। धीरः भव धीरो भव, विसर्गसन्धिः, उकारः गुणः। कृपणावृत्तिं मा अकृथाः, अत्र एकः व्याकरणविशेषः अस्ति। अकृथाः इति लुङ्लकारः। न मां योगे, मां इति अस्ति चेत् अकारस्य लोपः भवति। अत्र प्रश्नः कृतः नास्ति, तथापि जानन्तु। न मां योगे इति एकं सूत्रमस्ति। मा इत्यस्य प्रयोगः पूर्वमस्ति चेत् अकारस्य लोपः भवति। मा कृथाः। अनन्तरं कूपे पश्य, पयोनिधौ अपि पयोनिधावपि यान्तवान्तादेशसन्धिः, आवादेशः आगतः अस्ति। गृह्णाति तुल्यं, सत्यं। घटः गृह्णाति, घटो गृह्णाति, विसर्गसन्धिः, उकारः गुणः। अन्तिमं सुभाषितं तर्हि। भवन्ति नम्रास्तरवः फलोद्गमैः, अर्धमर्धमेव वदामि। भवन्ति नम्राः तरवः फलोद्गमैः, नवाम्बुभिः दूरविलम्बिनो घनाः, अनुद्धताः सत्पुरुषाः समृद्धिभिः, स्वभाव एवैष परोपकारिणाम्। भवन्ति नम्राः तरवः फलोद्गमैः, नवाम्बुभिः दूरविलम्बिनः घनाः, अनुद्धताः सत्पुरुषाः समृद्धिभिः, स्वभावः एव एषः परोपकारिणाम्। अस्मिन् सुभाषिते भर्तृहरिः परोपकारिणां स्वभावं वर्णयति। परोपकारिणः कीदृशाः भवन्ति इति चेत्, समृद्धिः प्राप्ता चेदपि नम्राः भवन्ति, न तु उद्धताः, गर्विताः न भवन्ति। वदति आरम्भे, तरवः फलोद्गमैः नम्राः भवन्ति। तरवः विशिष्य आम्रवृक्षान् पश्यन्तु। आम्रवृक्षाः ये भवन्ति, शाखासु नूतनाः आम्रशलाटवः, शलाटो कायि इत्यर्थे, आम्रफलानि भवन्ति चेत् शाखाः अधः एव लम्बन्ति। फलोद्गमैः तरवः
नम्राः भवन्ति फलोद्गमैः फलानाम् उद्गमनम् आरम्भः उत्पत्तिः फलानि आगतानि चेत् वृक्षाः इतोपि नम्राः भवन्ति फलोद्गमैः तरवः नम्राः भवन्ति तथैव घनाः घनाः नाम मेघाः मेघाः नवाम्बुभिः मेघेषु नूतनतया जलं पूर्णं भवति चेत् नवाम्बुभिः नवागतेन जलेन जलमित्यर्थे अम्बु इति शब्दः अस्ति तस्य बहुवचनम् अम्बुभिः तृतीया बहुवचनं नवाम्बुभिः नूतनजलैः घनाः स्थापयतु दूरविलम्बिनः भवन्ति अत्र स्थापयतु कुत्र तेषां दत्वा समीचीनं दत्वा गच्छतु नवाम्बुभिः दूरविलम्बिनः भवन्ति दूरं नाम सुदूरं यावत् लम्बन्ते आकाशतः भूमिपर्यन्तम् एव लम्बमानाः भवन्ति इत्युक्ते मेघे जलं नास्ति चेत् एवं गच्छन्ति जलमधिकमस्ति चेत् मेघः आकाशतः भूमिपर्यन्तम् एवं लम्बमानं भवति सुदीर्घं यावत् लम्बमानं भवति ज्ञातं न भवति वा मेघे जलम् अस्ति जलं नास्ति चेत् वेगेन गच्छति अधिकं जलमस्ति चेत् अधः अधः आगच्छति आकाशतः भूमिपर्यन्तम् एवं दूरपर्यन्तं लम्बमानं भवति मेघानां स्वभावः मेघानां स्वभावः अम्बुभिः जलैः मेघाः लम्बमानाः भवन्ति दूरविलम्बिनः भवन्ति जलमस्ति चेत् सुदूरपर्यन्तं विलम्बन्ते मेघाः फलानि सन्ति चेत् वृक्षाः नम्राः भवन्ति एवमेव सत्पुरुषाः समृद्धिभिः अनुद्धताः भवन्ति समृद्धयः सन्ति चेत् सत्पुरुषाः उद्धताः न भवन्ति उद्धताः गर्विताः अहङ्कारिणः न भवन्ति समृद्धिभिः सत्पुरुषाः अहङ्कारिणः न भवन्ति दर्पसहिताः न भवन्ति समृद्धिभिः सत्पुरुषाः अनुद्धताः भवन्ति उद्धताः न भवन्ति किमर्थमिति चेत् स्वभावः एव एषः परोपकारिणः एषः परोपकारिणः स्वभावः एव न वदामि एकवारं तरवः फलोद्गमैः नम्राः भवन्ति फलानि यदा आगतानि भवन्ति तदा वृक्षाः नम्राः भवन्ति नवाम्बुभिः घनाः दूरविलम्बिनः भवन्ति नूतनतया आगतेन जलेन जलैः इति उच्यते तात्पर्यं जलेन नूतनतया आगतेन जलेन घनाः मेघाः दूरं यावत् विलम्बन्ते आकाशतः भूमिसमीपपर्यन्तं लम्बमानाः भवन्ति दूरविलम्बिनः भवन्ति सत्पुरुषाः समृद्धिभिः अनुद्धताः भवन्ति समृद्धिः यदा प्राप्ता भवति तदा सत्पुरुषाः उद्धताः न भवन्ति नाम तेपि विनयशीलाः भवन्ति किमर्थमिति चेत् एषः परोपकारिणां स्वभावः एव ज्ञाताः सर्वे शब्दाः नम्राः तरवः नम्रास्तरवः विसर्गसन्धिः सकारः नवाम्बुभिः दूरविलम्बिनः नवाम्बुभिर्दूरविलम्बिनः विसर्गसन्धिः रेफः विलम्बिनः घनाः विलम्बिनो घनाः विसर्गसन्धिः उकारः गुणः अनुद्धताः सत्पुरुषाः अनुद्धतास्तत्पुरुषाः विसर्गसन्धिः सकारः स्वभावः एव स्वभाव एव एतद् विसर्गसन्धिः विसर्गस्य लोपः एव एषः एवैषः वृद्धिसन्धिः एषः परोपकारिणाम् एष परोपकारिणां
विसर्गसन्धिः विसर्गस्य लोपः भूत्वा अत्र नम्राः इति अधोमुखः अपि भवितुमर्हति। नम्राः एव अवनताः अन्यः शब्दः आवश्यकः अस्ति। अवनताः